तस्यैव सूत्रस्य एकं वार्तिकम् अवशिष्टमासीत्। एत्येतत्यूठिषु इति सूत्रस्य एकं वार्तिकम् अवशिष्टमासीत्। यद्यपि वार्तिकत्रयम् अस्माभिः चर्चितं, तथापि एकं वार्तिकम् अवशिष्टमासीत्। किन्तु ऋते च तृतीया समासे इति यद् वार्तिकम् अस्ति तस्य अस्माभिः प्रत्युदाहरणं न चर्चितमासीत्। प्रत्युदाहरणं किं भवति इति अस्माभिः ह्यः ज्ञातं खलु। प्रत्युदाहरणं किं भवति, कश्चन वदिष्यति? सूत्रस्य उदाहरणं तु उदाहरणं, किन्तु प्रत्युदाहरणं किम्? वार्तिकस्य उदाहरणं नहीं, तादृशम् उदाहरणं यत्र सूत्रस्य प्रवृत्तिः न भवति, तद् भवति प्रत्युदाहरणं। यत्र सूत्रस्य प्रवृत्तिः तत्तु उदाहरणं, किन्तु यत्र सूत्रस्य वार्तिकस्य वा प्रवृत्तिः न भवति तादृशस्थलप्रदर्शनं भवति प्रत्युदाहरणं। यथा अस्माभिः एत्येतत्यूठिषु किमिति अपवादः नहीं, अपवादः तो सूत्रं स्वयमेव भवति, किन्तु प्रत्युदाहरणं भिन्नं किञ्चित्। यथा अस्माभिः एत्येतत्यूठिषु इत्यस्य उदाहरणं दृष्टम्, उपैति उपैधते, किन्तु अस्य प्रत्युदाहरणम् आसीत् मा भवान् प्रेदिधत् इति प्रत्युदाहरणम् आसीत्। अत्र एजादि एज् धातुः नास्ति, अतः वृद्धिः न भवति इति दर्शयितुम् एकम् उदाहरणं यद्दत्तं तदेव प्रत्युदाहरणम् इत्युच्यते। इत्युक्ते तादृशम् उदाहरणं यत्र अस्माकं सूत्रस्य वार्तिकस्य वा प्रकृतसूत्रस्य वार्तिकस्य वा प्रवृत्तिः न भवति। अस्तु, तर्हि ऋते च तृतीया समासे इति वार्तिकस्य अस्माभिः उदाहरणं दृष्टम् आसीत्। किम् उदाहरणम् आसीत् अस्य? आम्, सुखार्थः। अत्र कः समासः वर्तते? अत्र विग्रहः कः? सुखार्थः इत्यस्य। आम्, विग्रहः कः? सुखेन ऋतः, सत्यं। तो अत्र तृतीया तत्पुरुष समासः भवति। सुखेन ऋतः सुखार्थः इति रूपम् अस्माकं निष्पद्यते। अस्तु, तर्हि सुख शब्दात् ऋत शब्दे परे अनेन ऋते च तृतीया समासे इति वार्तिकेन वृद्धिः कृता आसीत्। अस्तु, पुनः अस्य प्रत्युदाहरणं यच्छन्ति। ऋते च तृतीया समासे इत्यस्य प्रत्युदाहरणं यच्छन्ति। किमिति? तो अस्य प्रत्युदाहरणं दत्तं परमर्थः इति। किं प्रत्युदाहरणं दत्तं? परमर्थः। अत्र पश्यामः, एतत्तु उदाहरणं। पुनः प्रत्युदाहरणं यच्छन्ति परमर्थः, परम पुनः ऋतः। अत्र तृतीया समासः नास्ति। अत्र समासः भवति परमश्चासौ ऋतश्च। परमश्चासौ ऋतश्च। अत्र तृतीया समासः नास्ति, यतोहि अस्माभिः तृतीया विभक्ति अत्र न दृश्यते, अपि तु अत्र कर्मधारय समासः वर्तते। एतत् अस्माभिः स्पष्टतया समासप्रकरणे ज्ञास्यते, किन्तु अत्र तृतीया समासः नास्ति इति अस्माभिः ज्ञेयम्, अपि तु कर्मधारय समासः अस्ति। एतस्य नाम ज्ञेयम्। इदानीं पुनः विस्तरेण चर्चा समासप्रकरणे करिष्यते। तो परमश्चासौ ऋतश्च इति परमऋत इत्यवस्थायां परमशब्दात् ऋत शब्दः परे अस्ति, अतः अत्र तृतीया समासः नास्ति। तृतीया समासः अत्र नास्ति, अतः ऋते च तृतीया समासे इत्यनेन वृद्धिः न भविष्यति। वृद्धिः न भविष्यति चेत् यस्य सूत्रस्य सामान्येन विषयः तत् सूत्रं प्रवर्तते। अत्र कस्य सूत्रस्य विषयः अस्ति वदन्तु कृपया? परम उरणडपरा, किन्तु तथा पूर्वं किम्?
आम् आदिगुणः उरणरपर इति सूत्रद्वयं प्रवर्तते। पुनश्च अकार ऋकारयोः स्थाने किं विधीयते? अर इति। पुनः एतद् गुण भवति खलु। आदिगुणः इत्यनेन अकारः गुण विधीयते। पुनः उरणरपरः इत्यनेन अयम् अकारः रपरः सन्नेव प्रवर्तते। अतः परमर्थः इति रूपं भवति। किं रूपं भवति? परमर्थः। परमश्चासौ ऋतश्च। परमर्थः इत्यस्य अर्थः भवति मुक्तः इति। मुक्तः परमर्थः इति। एवं प्रकारेण ऋते च तृतीया समासे इत्यस्य प्रत्युदाहरणम् इदम्। इदानीम् एतत् स्पष्टं खलु? अग्रे चलामः। इदानीम् अस्माकम् अग्रिमं वार्तिकम् अस्ति प्रवत्सतर कम्बल वसनार्ण दशानां ऋणे। किं वार्तिकम् अस्ति? प्रवत्सतर। आम् वदन्तु। नहीं वृद्धि आम् आदिगुणः एव, यतोहि अत्र तृतीया समासः नास्ति। ऋत् शब्दः तु परे अस्ति किन्तु तृतीया समासः नास्ति। अतः ऋते च तृतीया समासे इत्यनेन अत्र वृद्धिः न भविष्यति। पुनः ऋत् शब्दे परे किमपि वृद्धिविधायकं सामान्यसूत्रं नास्ति। अतः गुण एव अत्र भविष्यति। इदानीम् अवर्णात् ऋते परे एवं किमपि सूत्रं वृद्धिविधानं न करोति, अपि तु ऋते च तृतीया समासे इत्येव ऋत् शब्दे परे वृद्धिविधानं करोति। किन्तु अस्य निमित्तं भवति तृतीया समासः भवतु। एकं कंडीशन ददाति एतद् वार्तिकं, तृतीया समासः भवतु। तदानीम् एव ऋत् शब्दे परे अवर्णात् ऋत् शब्दे परे पूर्वपदयोः स्थाने वृद्धिरेकादेशः। किन्तु परमश्चासौ ऋतश्च इत्यत्र ऋत् शब्दः तु परे अस्ति, किन्तु अस्माकं यत् कंडीशन वर्तते तृतीया समासः भवतु तत् पूर्णं न भवति। अतः अत्र परमार्थः इत्यत्र गुणः एव। स्पष्टं खलु? अस्तु अग्रे चलामः। पश्यामः अग्रिमं वार्तिकम् अस्ति प्रवत्सतर कम्बल वसनार्ण दशानां ऋणे। अस्तु, तो अत्र पदद्वयम् अस्माभिः कर्तुं शक्यते। एतावता एकं पदं, ऋणे इति द्वितीयं पदम्। एतत् अत्र ऋणे इति वर्तते। ऋणे अत्रापि एतद् वार्तिकमपि एतेदत्युक्षु इति सूत्रे एव पठितम्। अतः तस्य यः विषयः तत्रैव अस्यापि प्रवृत्तिः। अतः इत्युक्ते अयमपि वृद्धिविधानं करोति, वार्तिकमिदमपि वृद्धिविधानं करोति, किन्तु सामान्येन अवर्णात् परे नहीं, अपि तु अत्र स्थानी इत्युक्ते स्थानेः पूर्वांशः दत्तः अस्माकं कृते। पश्यामः अत्र किं किम् अस्ति। एतत् षष्ठ्यन्तं पदमस्ति, पूर्वपदं प्रवत्सतर कम्बल वसनार्ण दशानाम् इति षष्ठ्यन्तं पदमस्ति। पुनः ऋणे इति सप्तम्यन्तं पदमस्ति, किन्तु अत्र पञ्चम्यर्थे षष्ठी वर्तते। इत्युक्ते यस्मिन् अर्थे पञ्चमी विभक्तिः भवति तस्मिन्नेव अर्थे अत्र षष्ठी वर्तते। एतत् विभक्तेः अर्थः यदि कस्य अन्यस्याः विभक्तेः अन्यो अर्थः भवति तर्हि स अर्थः अस्माभिः व्याख्यया एव निश्चेतव्यः। अपि च अत्र व्याख्यासु दृष्ट्वा एतदायाति यत् अत्र षष्ठी विभक्तिः या अस्ति सा पञ्चम्यर्थे षष्ठी अस्ति। अतः अत्र पञ्चमी इत्यस्य यः अर्थः भवति स एव अर्थः अस्य षष्ठ्यन्तस्य पदस्य भविष्यति। तो पञ्चम्यन्त पदस्य सामान्येन पञ्चम्यन्तं पदं दृष्ट्वा का परिभाषा आगच्छति? आम्, तस्मात् इत्युत्तरस्य। अतः किं भवति? पञ्चम्यन्तं यत् पदं तस्मात् उत्तरस्य, तो तत् पूर्वं भवतु, तस्मात् उत्तरस्य कार्यं भवति। तो अत्रापि एवं प्रकारेण तस्मात् इत्युत्तरस्य इति सूत्रसहकारेण अत्र प्र इति शब्दानन्तरम् अत्र बहवः शब्दाः सन्ति। पश्यामः पूर्वं
अत्र प्र अस्ति, पुनः वत्सतर, पुनः कंबल। आं वदन्तु। कश्चन प्रश्नः अस्ति वा? अस्तु, अग्रे चलामः। प्र वत्सतर कंबल वसनान् वसन। अस्तु, ऋण ऋण पुनः दश, एते शब्दाः अत्र सन्ति। अस्तु, अत्र वार्तिके एतत् पूर्वपदं यत् अस्ति, प्रवत्सतर कंबल वसनान् दशानाम् इत्यत्र एतानि पदानि सन्ति। सन्धिविच्छेदं कृत्वा पश्यामः चेत् एतानि पदानि सन्ति। एतेभ्यः परे इत्यर्थः लभ्यते। इत्युक्ते एतत् पूर्वं भवतु। एतस्मात् प्रशब्दात् ऋणे परे, ऋणे इत्यस्य सप्तम्यन्तं पदमस्ति, अतः परे इत्यर्थः लभ्यते खलु। अतः अस्य अर्थः एवम् आयाति, प्र इति उपसर्गात् ऋण शब्दे परे द्वयोः स्थाने वृद्धिरेकादेशः। एवमेव वत्सतर शब्दात् ऋणे शब्दे परे द्वयोः स्थाने वृद्धिरेकादेशः। तथैव कंबल शब्दात् ऋण शब्दे परे द्वयोः स्थाने एक पूर्वपरयोः स्थाने वृद्धिरेकादेशः स्यात्। तथैव वसन शब्दात् ऋण शब्दे परे पूर्वपरयोः स्थाने वृद्धिरेकादेशः। ऋण शब्दात् च ऋण शब्दे परे पूर्वपरयोः स्थाने वृद्धिरेकादेशः स्यात्। पुनः दश शब्दात् ऋण शब्दे परे पूर्वपरयोः स्थाने वृद्धिरेकादेशः स्यात्। अत्र कः आदेशः? वृद्धिः। अस्तु, पश्यामः। अत्र सर्वत्र वयं पश्यामः चेत् प्रायः वृद्धेः गुणस्य विषयः अस्ति। पश्यामः, अत्र अवर्णात् ऋकारः परे अस्ति खलु, अतः आदिगुणः इति सूत्रम् आगच्छेत्। तो अत्र गुणः भवेत्, किन्तु गुणः न भवति, अपितु वृद्धिः भवति। अस्तु, तथैव सर्वत्रापि वयं पश्यामः चेत् अत्रापि अवर्णः, अत्रापि अवर्णः, अत्रापि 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 सर्वत्र अवर्णात् ऋकारः परे अस्ति। अतः सर्वत्रापि गुणस्य विषयः भवति, किन्तु गुणः मास्तु, अपितु प्रवत्सतर कंबल वसनान् दशानां ऋणे इत्यनेन वृद्धिः एव भवतु इति शास्त्रं विदधाति। अस्तु, तर्हि अत्र वृद्धिः करणीया। ऋण इत्यस्य अत्र अकार ऋकारयोः स्थाने कः वृद्धिः? आर्। अस्तु, तर्हि किं रूपं भविष्यति? ऋण प्रारण, पुनः विभक्तिः आयाति, प्रारणम् इति रूपं भवति। प्रारणं विभक्तिः आयाति, नपुंसकलिङ्गे प्रारणं भवति। अस्तु, प्रारणम् इति अस्य ऋण शब्दस्य इत्युक्ते यत् वयं जानीमः ऋण शब्दं, स एव अर्थः अस्य सामान्येन, कश्चन विशेषार्थः नास्ति। अतः प्रकृष्टं ऋणं प्रारणम्। अस्तु, पुनः तथैव वत्सतर ऋण इत्यत्र उभयोः स्थाने पूर्वपरयोः स्थाने वृद्धिरेकादेशः भविष्यति। तर्हि कः शब्दः अत्र भविष्यति? वदन्तु कृपया। वत्सतर ऋण पूर्णं वदन्तु। आम्, वत्सतरार्णम्। वत्सतरार्णम्, यतो हि अरि इत्यनयोः स्थाने आर् इति वृद्धिः जायमाना अस्ति। अस्तु, वत्सतरार्णम्। तथैव वत्सतर उच्यते इत्युक्ते शिशुवत्सः। शिशुवत्सः इत्युक्ते गोबालः भवति खलु, गो या बालकः भवति स वत्स इत्युच्यते। स एव शिशुवत्सः वत्सतर इत्युच्यते।
वत्सतराय ऋणं वत्सतरायणम् एवं कर्तुं शक्यते अत्र समासः। पुनः कम्बलशब्दः अस्ति तस्मात् ऋणशब्दः परे भवति। तर्हि अत्र कः आदेशः भवतु? अत्र गुणः वा वृद्धिः वा? वृद्धिः सूत्रेण केन सूत्रेण भविष्यति अथवा केन वार्तिकेन भविष्यति? वार्तिकेन भविष्यति खलु? आम् सत्यं। प्रवत्सतर कम्बल वसनान दशानां ऋणे इति वार्तिकेन कम्बलशब्दात् ऋणशब्दे परे पूर्वपरयोः स्थाने वृद्धिरेकादेशः। अतः किं रूपं भविष्यति? कम्बलार्णम्। अस्तु, कम्बलाय ऋणं कम्बलार्णम्। पुनः वसन वसन शब्दात् ऋण शब्दः परे अस्ति। अतः अत्रापि कः आदेशः? वृद्धि आदेशः। किं रूपं भविष्यति? वसनार्णम्। अस्तु, वसनार्णम्। अत्र वृद्धिः केन वार्तिकेन? आम् सत्यं, प्रवत्सतर कम्बल इति वार्तिकेन। पुनः ऋणशब्दात् ऋणशब्दे परे अपि वृद्धि आदेशः भविष्यति। तर्हि किं रूपं भविष्यति? ऋणार्णं। सत्यं, ऋणार्णं। ऋणाय ऋणम्। ऋणाय ऋणम् इत्युक्ते अहं कुतश्चित् ऋणं स्वीकृतवती, किन्तु तत् दातुं मत्पार्श्वे इदानीमपि धनं नास्ति, किन्तु यस्मात् मया ऋणं स्वीकृतं सः याचते। अतः अहं कुतश्चित् अन्यतः ऋणं स्वीकृत्य तस्य ऋणं ददामि। तदेव उच्यते ऋणार्णम् इति। ऋणाय ऋणं यत् स्वीक्रियते तत् ऋणार्णम्। अस्तु, पुनः दशार्णम्। दशशब्दात् ऋणशब्दे परे एवमेव दशार्णम् इति रूपं भवति। यद्यपि एतत् सर्वमपि प्रसाद्य अत्र न दर्शितं, किन्तु एतत् सञ्ज्ञानं भवतु अस्माकं। यतोहि प्रवत्सतर कम्बल वसन ऋण दशशब्दात् परे यदा ऋणशब्दः भवति तदा पूर्वपरयोः स्थाने वृद्धिरेकादेशः। आं वदन्तु। आं दशार्णम्। इदानीं सम्यक् खलु? अस्तु, स्पष्टं वा? तर्हि अत्र एकः किमिति? इत्युक्ते एतत् किम् अस्ति? ऋणशब्दे परे प्राणम् इति नपुंसकलिङ्गस्यैव प्रयोगः अस्माभिः दृश्यते। अतः तत्र नपुंसकलिङ्ग किम् अस्ति? शब्दाः पूर्वतः एव सिद्धाः सन्ति, तेषां लिङ्गमपि प्रायः निर्धारितम् अस्ति। अतः कस्मिन् लिङ्गे ऋणं किम् अस्ति? ऋणं नपुंसकलिङ्गम् अस्ति। अतः ऋणशब्दे परे इत्युक्ते ऋण अर्थम् एव वदन् अस्ति एतत् सर्वमपि। कस्यापि कृते ऋणं भवतु, किन्तु अस्ति तु ऋणम् एव। अतः नपुंसकलिङ्गे प्रयोगः ऋणं वक्तुं। प्राणम् इति प्रकृष्टं ऋणं, वत्सतराय ऋणं वत्सतरार्णम्। अतः ऋणम् इत्यर्थः प्रधानमस्ति। ऋणं च नपुंसकलिङ्गस्य रूपं भवति। अतः सर्वोऽपि प्रयोगः नपुंसकलिङ्गे आगतः। स्पष्टं खलु? अस्तु, अत्र एकः विषयः इतोपि अस्ति। अत्र पश्यामः, प्रवत्सतर इति तु एवम् एव, कम्बल इति एवम् एव, पुनः वसन एवम् एव। अस्तु, प्रवत्सतर कम्बल वसन पुनः अत्र आकारः अस्ति वसनार्ण वर्तते। वसन शब्दात् ऋण शब्दे परे अत्रापि वार्तिकस्य स्वरूपं पश्यामः चेत् अत्रापि वसन शब्दात् ऋण शब्दे परे, वसन शब्दात् ऋण शब्दे परे अत्र कः आदेशः भवतु? वसन शब्दानन्तरं यदा ऋण शब्दः अस्ति तर्हि कः आदेशः भवति? गुणः अथवा वृद्धिः? वृद्धि आदेशः। केन वार्तिकेन? अस्तु, तर्हि अनेनैव वार्तिकेन अत्रापि वृद्धि आदेशः क्रियते। वसन ऋण यत् वार्तिकस्वरूपम् अस्ति तत्रापि अनेनैव विधानेन वृद्धिं
जाता, अतः वसनार्णं किं रूपं भवति? वसनार्णम्। अस्तु, तर्हि अत्र समासः अस्ति, अतः वसनार्ण इति रूपम् अस्माभिः अत्र दृश्यते। स्पष्टं खलु? यतो ऋणशब्दात् ऋणशब्दे परे इति वक्तव्यं, मध्ये ऋणशब्दः अस्ति, वसनशब्दात् ऋणशब्दे परे च प्रत्ययादेशः भवति, अतः अत्रापि वृद्धिः। एतावता अस्माकं विषयः प्रायः स्पष्टमस्ति। अस्तु, ह्यः एकः प्रश्नः आसीत् यत् प्रौढः प्रौढी इति पृष्टमासीत् खलु। प्रौढी इति किं स्त्रीलिङ्गे एव अस्ति? मया उक्तमासीत् आम्, अहम् एतद् वदिष्यामि श्वः। एतत् स्त्रीलिङ्गे एव अस्ति। अस्तु, यतोहि स्त्रियां तिन् इति सूत्रेण अत्र तिन् प्रत्ययः अस्ति। स्त्रीलिङ्गे अस्ति इति तु निश्चितं, किन्तु तदपि भावे प्रयोगः भवति। भावे प्रयोगः भवति तस्य, प्रौढता इत्यर्थः आयाति तस्य, किन्तु स्त्रीलिङ्गं वक्तुम् एव प्रौढी इत्यस्य भावे प्रयोगः करणीयः। अतः प्रौढी इत्यनेन किमपि स्त्रीलिङ्गं वक्तव्यं चेत् वक्तुम् अर्हामः वयं। प्रौढी भाषा, प्रौढी वाणी, एवं प्रकारेण स्त्रीलिङ्गं वक्तुं प्रौढी इति विशेषणं प्रयोक्तव्यम्। एतत् तिन् प्रत्ययान्तम्। अस्तु, एकः विषयः इतोपि, प्रौढः यः आसीत्, प्रौढः इति क्तप्रत्ययान्तम्। अस्तु, अस्य क्तप्रत्ययान्तस्यापि स्त्रीलिङ्गं रूपं भवति, किन्तु तत् किं रूपं भविष्यति? प्रौढा इति रूपं भवति खलु। प्रौढः एवम् अस्माभिः विशेषणरूपेण तान्तस्य प्रयोगः कर्तुं शक्यते। ये जानन्ति ते अवगच्छन्तु। पुनः येषां कृते नूतनः विषयः, तेषां कृते अग्रे एतत् चर्चयिष्यते, चिन्ता नास्ति। तो क्तप्रत्ययान्तस्यापि रूपं भवति स्त्रीलिङ्गे, किन्तु तत् टाप् प्रत्ययः तत्र क्रियते, किन्तु एतत् तिन् प्रत्ययान्तं रूपं यद् भवति तस्य पुल्लिङ्गः पुनः न भवति, प्रौढी इत्येव रूपं भविष्यति। अस्तु, अग्रे चलामः इदानीम्। आं वदन्तु। एकः प्रश्नः अस्ति, अत्र प्रौढः पुल्लिङ्गम् नहीं, पुल्लिंग इसका नहीं होगा, क्योंकि यहाँ क्या है, यहाँ क्ता प्रत्यय आया है प्रौढ़ में। क्ता प्रत्यय के जो है तीनों लिंगों का विधान किया गया है। क्ता प्रत्ययान्त किमपि वक्तुम् इच्छन्ति वा? नो चेत् म्यूट् कुर्वन्तु। तो प्रौढ़ जो है वो क्ता प्रत्ययान्त रूप है। क्ता प्रत्ययान्त का तीनों लिंगों में प्रयोग करने का विधान किया गया है। इत्युक्ते क्ता प्रत्ययान्तः शब्दः विशेषणत्वेन प्रयुज्यते। विशेष्य यदि पुल्लिङ्गः तर्हि पुल्लिङ्गे प्रयोगः प्रौढः बालकः, प्रौढा बालिका, प्रौढं पुस्तकम् एवम् अस्माभिः वक्तुं शक्यते। किन्तु तिन् प्रत्ययान्तस्य त्रिषु लिङ्गेषु विधानं नोक्तम्, अपि तु सूत्रं किमस्ति? स्त्रियां तिन्। एतस्य अर्थः सुनिश्चितः वर्तते। स्त्रियाम् एव तिन् प्रत्ययः भविष्यति, स्त्रीलिङ्गे एव तिन् प्रत्ययः भविष्यति। तस्य पुल्लिङ्गः नपुंसकलिङ्गः च न भवति। पुनः पुल्लिङ्ग नपुंसकलिङ्ग प्रयोगः करणीयः चेत् तान्तेन सः प्रयोगः साधनीयः, किन्तु अस्माभिः तिन् प्रत्ययान्तस्य प्रयोगः करणीयः चेत् स्त्रीलिङ्गे एव। यद्यपि द्वयोः अर्थः प्रायः समानः एव, तथापि एतत् क्ता प्रत्ययान्तः अस्ति, भूतकाले भी प्रयुज्यते, पुनः एतत् भावे प्रयुज्यते, तिन् प्रत्ययान्तः। स्पष्टं वा? किञ्चित् ये जानन्ति, ये पृष्टवन्तः तेषां स्पष्टं वा? शेखर जी स्पष्टम् अस्ति? एवमस्ति। आं वदन्तु। यदि वयं तिन् प्रत्ययं योजयामः आम्, तर्हि प्रौढी इदं स्यात्। आम्, विसर्गरूपमेव भवति प्रौढी इति। प्रौढी ह्रस्वः भवति, पुनः विसर्गः भवति छन्तव्याहं, प्रौढी इति रूपं भवति। प्रौढिः एतद् रूपं भवति। आम् इति
अस्तु, स्पष्टं वा? अस्तु, अग्रे चलामः तर्हि। अद्य अस्माकं दिनत्रयानन्तरं किमिति? ह्रस्वः, यतोहि क्तिन् प्रत्ययः अस्ति खलु, क्तिन् अस्ति। तर्हि अत्र ककारस्य इति संज्ञा नकारस्य इति संज्ञा ह्रस्वति इति अवशिष्यते, अतः प्रौढी इति ह्रस्वं रूपं भवति, दीर्घः नास्ति। अस्तु, मया एतत् हिन्दी वासनाकारणात् तत्र प्रौढी इति लिखितं, किन्तु संस्कृते प्रौढी मते शब्दसदृशम् एव, प्रौढी प्रौढी प्रौढयः एवं भविष्यति तस्य रूपम्। अग्रे चलामः इदानीम्। आं वदन्तु, कृपया वदन्तु। इत्युक्ते किम् अस्ति पश्यन्तु, एतस्य वस्तुतः अहं समाधानं तु क्वापि न पठितवती, किन्तु स्वमत्या यदि समाधानं यच्छामि चेत् लिङ्गानुशासनं किम् अस्ति, व्याकरणशास्त्रात् बहिर्भूतम् अस्ति। व्याकरणशास्त्रं किञ्चित् एतत् नियमसाधकं शास्त्रम् अस्ति, किन्तु लिङ्गानुशासनं यदस्ति तत्र सामान्येन लोकानुसारं लिङ्गम् उक्तम् अस्ति, किन्तु एवं सुनिश्चितं नास्ति यत् अस्य शब्दस्य अयमेव लिङ्ग एतदेव लिङ्गम् इत्युक्ते भेदः तत्र न भवितुम् अर्हति इति सुनिश्चितं नास्ति। यतोहि लिङ्गं किम् अस्ति, शास्त्राधीनं नास्ति अपि तु लोकाधीनम् अस्ति। एका पङ्क्तिः अपि वर्तते, लिङ्गम् अशिष्यं लोकाश्रयत्वात् लिङ्गस्य। अस्याः पङ्क्तेः अर्थः भवति लिङ्गविधायकं शास्त्रम् इत्युक्ते भाष्यकारः अस्ति खलु, महाभाष्यकारः यः अस्ति तेन लिङ्गानुशासनस्य प्रत्याख्यानं कृतमस्ति। इत्युक्ते लिङ्गानुशासनं न करणीयं। किमर्थम् इति चेत् लोकाश्रयत्वात् लिङ्गस्य, एतत् लिङ्गं यद् भवति तत् लोकाश्रयं भवति। इदानीं वयं बहुषु क्षेत्रेषु बहुभ्यः क्षेत्रेभ्यः अत्र समवेताः स्मः अस्मिन् संवादे। तो मम क्षेत्रे यल्लिङ्गं कस्यचित् शब्दस्य उच्यते तत् प्रायः दक्षिणभारते नोच्यते तस्मिन्नेव लिङ्गे, लिङ्गपरिवर्तनं भवति। अतः लिङ्गं किमस्ति, लोकाधीनं भवति, अतः तस्य इदमित्थम् इति वक्तुं न शक्यते। अतः सामान्यविधानं लिङ्गानुशासने कृतं, किन्तु शास्त्रेण अस्य निश्चयोऽपि क्रियते। अतः तत्र लिङ्गानुशासने यल्लिखितं तिङन्तं स्त्रीलिङ्गे भवतु इति एतत् प्रामाणिकं भवति। इदानीं कथं, स्त्रियां तिन् इति सूत्रं दृष्ट्वा इदानीं तिन् प्रत्ययान्तस्य कश्चन नपुंसकलिङ्गे पुल्लिङ्गे वा प्रयोगं कर्तुं न अर्हति। अस्तु, स्पष्टं खलु? अस्तु, अग्रे चलामः इदानीं। पश्यामः अस्माकम् अग्रिमं सूत्रम्। अस्तु, तर्हि अत्र पङ्क्तिं पश्यामः किञ्चित्। अत्र एतत् उदाहरणं दत्तं, प्रवत्सतरकम्बलवसनार्ण दशानां ऋणे इत्यस्य प्राणं वत्सतराणम् इत्यादि पदेन अग्रे यानि अपि उदाहरणानि अत्र साधितानि तानि अवगन्तव्यानि। अस्तु, अग्रे चलामः। अस्माकम् अग्रिमं सूत्रमस्ति उपसर्गाः क्रियायोगे। उपसर्गाः क्रियायोगे इदानीम् उपसर्गसंज्ञायाः प्रसङ्गः आयास्यति। पुनश्च वयं बहुधा एतत् उक्तवन्तः खलु, क्रियायोगे प्र इति उपसर्गः, उप इति उपसर्गः बहुधा अस्माभिः प्रयोगः कृतः खलु, किन्तु तस्य उपसर्गसंज्ञा कुत्र भवति इति शास्त्रम् इदानीं निर्धारयति। एतत् किं सूत्रमस्ति, उपसर्गाः क्रियायोगे। क्रियायोगे इत्यत्र सप्तम्यन्तं रूपमिदम् उपसर्गः इति प्रथमा बहुवचनान्तं रूपमस्ति। अतः क्रियायोगे उपसर्गाः भवन्ति इति सामान्येन अस्य आयाति अर्थः, किन्तु अत्र कस्य उपसर्ग इति संज्ञा वर्तते अत्र। अस्तु,
उपसर्गः इति किम् अस्ति? एतत् उपसर्गः क्रियायोगे इति संज्ञाविधायकं सूत्रम् अस्ति। एतत् सन्धिविधायकं सूत्रं नास्ति इति अवधेयम्। अत्र संज्ञा भवति उपसर्गः इति। अस्तु, उपसर्ग संज्ञा अस्ति अत्र। पुनः संज्ञी अत्र किम् अस्ति इति अत्र न दत्तम् अस्ति। पुनः कदा उपसर्ग संज्ञा भवति इति ज्ञापितम्। क्रियायोगे उपसर्ग संज्ञा भवति इति सूत्रस्य सामान्यर्थः। किन्तु केषाम् उपसर्ग संज्ञा भवति इति अस्माभिः सूत्रस्वरूपं दृष्ट्वा न ज्ञायते। अतः मया बहुधा उक्तम् एतदेव यत् सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र। इत्युक्ते यत् पदं सूत्रे न दृश्यते तत् पदं सूत्रान्तरेण अनुवर्तनीयम्। अतः उपसर्गः क्रियायोगे इति सूत्रे संज्ञिपदं न दृश्यते। अतः संज्ञिपदं कुतश्चित् आयास्यति अत्र। तत् कुतः आयाति इति चेत् प्रादयः इति सूत्रम् अस्ति। क्वचित् क्वचित् प्रादयः उपसर्गः क्रियायोगे इति संश्लिष्टः पाठोऽपि अस्ति। क्वचित् प्रादयः पुनः उपसर्गः क्रियायोगे इति विभज्य पाठोऽपि अस्ति। अतः यदा विभज्य पाठः उपसर्गः क्रियायोगे इति पाठः तदा प्रादयः इति सम्पूर्णं सूत्रम् अत्र अनुवर्तते। एतयोः संख्यां पश्यामः चेत् प्रादयः इत्यस्य संख्या एतत् उपसर्गः क्रियायोगे इत्यस्य का संख्या अस्ति चेत् 1 4 पुनः 59। एषा संख्या उपसर्गः क्रियायोगे इत्यस्य। पुनः इतः साक्षात् पूर्वम् एव अस्ति प्रादयः इति। अस्तु, एतस्य संख्या वर्तते, आम् सत्यं, साक्षात् पूर्वमेव अस्ति प्रादयः इति। तर्हि अस्माकं सूत्रार्थः एवं प्रकारेण आयाति प्रादयः क्रियायोगे उपसर्गाः इति। एवम् एव सामान्येन वक्तुं शक्यते प्रादयः क्रियायोगे उपसर्गसंज्ञकाः भवन्ति। किं वक्तुं शक्यते? एतत् मार्जयामि वा? स्पष्टमस्ति खलु? अस्य अर्थः भवति प्रादयः इति पूर्वसूत्रम् अनुवृत्तम्। प्रादयः क्रियायोगे इति पदम् अस्माकं सूत्रे अस्ति। क्रियायोगे उपसर्गसंज्ञकाः भवन्ति। उपसर्गसंज्ञकाः भवन्ति इति क्रियायाः अध्याहारः करणीयः। यतोहि क्रियां विना वाक्यं न भवत्येव। अस्तु, प्रादयः क्रियायोगे उपसर्गसंज्ञकाः भवन्ति इति सूत्रार्थः निष्पद्यते। अत्र क्रियायोगे इत्युक्ते क्रियायाः यदा योगः भवति तदा इत्यर्थः आयाति। एतत् तु शब्दशः अस्माभिः अर्थः ज्ञायते। यत्र क्रियायाः योगः भविष्यति तदा प्रादीनाम् उपसर्गसंज्ञा भविष्यति। किन्तु अत्र उपसर्ग इति संज्ञा, अतः अस्य विवेचनम् अस्माभिः कर्तुं न शक्यते। संज्ञा केवलं संज्ञा अस्ति, तद्वारकम् एव संज्ञायाः संज्ञानं भवतु। अतः उपसर्ग इति संज्ञा, अस्य विचारः अत्र न कर्तुं शक्यते। पुनः क्रियायोगे इति अस्य शब्दस्य अर्थः स्पष्टः। एकः शब्दः अस्ति नूतनः अस्माकं पार्श्वे, प्रादयः इत्यत्र बहुव्रीहिसमासः। आदिर्येषां, कः अर्थः अस्य? आदिर्येषां ते प्रादयः। ते अत्र बहुव्रीहिसमासः। आदिर्येषां ते प्रादयः। इदानीं केषाम् आदौ अस्ति इति स्वयमेव ग्रन्थकारः अत्र ब्रवीति। पश्यामः, उपसर्गः क्रियायोगे इत्यस्य अर्थः लिखितः। प्रादयः क्रियायोगे उपसर्गसंज्ञाः स्युः। पुनः प्र, परा, अप, सम, अनु, अव, निस्, निर, दुस्, दुर्, बी, आङ्, नि, अधि, अपि
उत अपि प्रति परि उप एते प्रादयः इति प्रादीनां गणना स्वयमेव ग्रन्थे कृतमस्ति। एतत् 21 प्रादयः भवन्ति। कति भवन्ति? प्रादयः 21। केचित् एतत् गणनां कुर्मः। प्र परा अप सम अनु अव निस् निर् दुस् दुर् वि आङ् नि अदि अपि अति सु उत् अभि प्रति परि उप 18 22। अस्तु 22 प्रादयः। एतेषां प्रादीनां क्रियायोगे उपसर्गसंज्ञा भवति। पुनः क्रियायोगे इत्यस्यापि किञ्चित् स्पष्टीकरणम् एते दास्यन्ति। क्रिया धातुद्वारकम् एव सिद्ध्यति, अतः द्वितीयं सूत्रम् अपि आयास्यति। अतः अत्र किं किम् अस्ति? सर्वेषां पार्श्वे ग्रन्थः अस्ति खलु? नास्ति चेत् अत्र लेखनस्य आवश्यकता अस्ति। प्रादीनां लेखनस्य आवश्यकता अस्ति। अस्तु, तर्हि ग्रन्थे पश्यामः। प्र परा अप सम अनु अव निस् निर् दुस् दुर् वि आङ् नि अधि अपि अति सु उत् अभि प्रति परि उप एते प्रादयः 22। अत्र किम् अस्ति? अत्र एतेषु क्वचित् उत् इति पाठः दृश्यते, क्वचित् उद् इति पाठः दृश्यते, किन्तु बहुत्र ग्रन्थेषु लिखितं यत् उद् इति पाठः सम्यक् अस्ति। उत् अभि यत् उक्तं तत् उद् अभि इति भवेत्, उद् भवेत्। यतोहि उदस्थास्तम्भो पूर्वस्य एवं प्रकारेण अन्यत् अपि प्रमाणं भवति येन उत् इति प्रादिषु नास्ति, अपि तु उद् इति वर्तते इति आयाति। मत्पुस्तकेपि उद् इति पाठः वर्तते, किन्तु तस्य उद् इति प्रामाणिकत्वं स्वीकृतमस्ति टीकासु। एवं प्रकारेण एते ये प्रादयः सन्ति प्रपरा इत्यादयः, तेषाम् उपसर्गसंज्ञा भविष्यति क्रियायोगे। यथा अस्माभिः एतत् वक्तुं शक्यते, प्रकर्षेण प्रपठति इति वदामः। यथा प्र पुनः पठति। पठति इति क्रिया अस्ति खलु? पठन क्रिया अस्ति अत्र, अतः पठति इति क्रिया। अस्याः क्रियायाः प्र इत्यनेन योगः अस्ति। योगः इत्युक्ते साहचर्यम् अस्माभिः सामान्येन वक्तुं शक्यते। तर्हि अत्र प्रपठति इत्यत्र प्र इत्यस्य उपसर्गसंज्ञा भविष्यति इत्येव अस्माकं सूत्रं वदति। प्र इत्यस्य अत्र उपसर्गसंज्ञा। एवम् एव यत्र कुत्रापि क्रियायाः योगः, एषा का क्रिया? क्रिया। अत्र प्र इत्यस्य क्रियायोगः वर्तते इति वक्तुं शक्यते। अतः क्रियायोगे प्र इत्यस्य का संज्ञा भविष्यति? क्रियायोगे उपसर्गसंज्ञा। केन सूत्रेण? उपसर्गाः क्रियायोगे इति सूत्रेण क्रियायोगे प्रादीनाम् उपसर्गसंज्ञा भवति। प्रादयश्च 22। केचते इति अस्माभिः स्मरणीयं, यतोहि तत्र तत्र प्रयोगसाधनाय अस्माकं भाषासौष्ठवे एतत् लाभाय भविष्यति। अस्तु, अग्रे चलामः। आं वदन्तु। हाँ, तो उसको उपसर्ग नहीं कह सकते हैं। फिर उनकी या तो प्रादि शब्द से कहिए, या फिर इनकी निपात संज्ञा भी होती है, वो भी कह सकते हैं। वो शायद इसमें नहीं है, लघु कौमुदी में निपात संज्ञा विधायक अगर आगे आएगा तो हम देखेंगे, किंतु इदानीं अत्र न दत्तम अस्ति एतावता तु। अतः इदानीं यावत् अस्य क्रियायोगे उपसर्ग संज्ञा एव भवति, किंतु इनको निपात कहा जाता है, प्रादि शब्द से इनका व्यवहार है ना।
किंतु अगर जब तक क्रिया का योग ना हो तो हम इनको उपसर्ग शब्द से इनका व्यवहार नहीं कर सकते हैं। सिद्धान्तकौमुद्यामस्ति आम सिद्धान्तकौमुद्यामस्ति अस्माकं पाठे नास्ति इदानीम्। अस्तु अस्तु अग्रे चलामः तर्हि, अथवा कश्चन अन्यः प्रश्नः अस्ति? अन्यः कश्चन प्रश्नः अस्ति? अग्रे चलामः तर्हि। तो उपसर्गः क्रियायोगे अनेन केवलम् उपसर्गसंज्ञायाः विधानं क्रियते। अस्याः उपसर्गसंज्ञायाः इदानीं वयं यदा एहि पररूपम् इति पठिष्यामः तदा प्रयोगः भविष्यति। अतः ततोपि पूर्वम् अस्माभिः एतत् उपसर्गात् धृति धातौ इति यदा पठिष्यते तदापि अस्य प्रयोगः भविष्यति। यत्र कुत्रापि उपसर्ग शब्दस्य उपादानं भविष्यति तत्र अस्माभिः अवगन्तव्यं प्रादीनां क्रियायोगः अस्ति अत्र, अतः प्रादीनाम् अत्र उपसर्गसंज्ञा जाता अस्ति। एतदेव कार्यम् उपसर्गाः क्रियायोगे इति सूत्रस्य केवलं संज्ञासूत्रम् इदं भवति। पुनः अत्र संज्ञा तु अस्माकम् उपसर्गाः सन्ति। उपसर्ग इति संज्ञा वर्तते। पुनः संज्ञे के सन्ति अत्र? संज्ञे का अस्ति अत्र? कश्चन वक्तुम् अर्हति? आम्, यतोहि प्रादीनाम् एव उपसर्गसंज्ञा विधीयते। अस्तु, तर्हि एतत् संज्ञे। अग्रे चलामः इदानीम्। अस्माकम् अग्रिमं सूत्रमस्ति भूवादयो धातवः। किं सूत्रमस्ति? भूवादयो धातवः। एतदपि संज्ञासूत्रम् अस्ति। अनेन संज्ञासूत्रेण धातुसंज्ञा विधीयते। का संज्ञा विधीयते? धातुसंज्ञा विधीयते। किन्तु केषां विधीयते इदानीं पश्यामः। भूवादयो धातवः। अस्तु, अत्र धातवः इत्यंशः तु संज्ञाखण्डः अस्ति, अतः अस्माभिः न विचारणीयः इदानीम्। अत्र पश्यामः भूवादयो इति अस्ति पदम्। एतत् समस्तं पदं भवति। अत्र भूश्च, अत्र समासं पश्यामः, किञ्चित् अवधानेन द्रष्टव्यम्। भूश्च वाश्च इति भुवौ। अस्तु, भूश्च वाश्च इत्युक्ते अत्र भू अस्ति एकं, पुनः वा अस्ति अपरं। भूश्च वाश्च इति भुवौ। पुनः द्वितीयः अंशः अस्य भवति आदिश्च इति आदि। किं रूपं भवति? आदि। आदि इति द्वितीय प्रथमा विभक्तेः द्विवचनम् अस्ति। आदि आदि। अस्तु, पुनः भूतौ आदि। अत्र उभयत्रापि द्वन्द्वसमासः वर्तते। भूश्च वाश्च इति भूवौ अत्रापि द्वन्द्वसमासः अस्ति। कः द्वन्द्वस्य कः भेदः भवति अत्र? कः द्वन्द्वसमासः अस्ति अत्र? कश्चन वदिष्यति वा? इतरेतरयोगसमाहारः वा? इतरेतरयोगद्वन्द्वः अस्ति। किमर्थम्? वचनस्य प्रयोगः अस्ति, अतः इतरेतरयोगद्वन्द्वः इति अस्माभिः अवगम्यते। भूश्च वाश्च इति भूवौ, पुनः आदिश्च इति आदि। पुनः तृतीय अंशः अस्माकं प्रयोगसाधकांशः भवति भूवौ आदि येषां ते किमुच्यन्ते? भूवादयः। एषः अंशः एनं प्रयोगं साधयति। भूवौ आदि येषां ते भूवादयः। अस्तु, इदानीम् अस्य अर्थं विचारयामः। भू इति अस्तु, एतत् पश्यामः पूर्वम्। अत्र आदिशब्दद्वयम् अस्ति।
एक आदिशब्दः अत्र प्रभृतिवाचकः। अस्य अर्थः भवति प्रभृति। प्रभृति इत्युक्ते तथा आरभ्य प्रभृति। अस्तु, प्रभृति इत्यर्थः भवति एकः आदिशब्दस्य। पुनः द्वितीयस्य आदिशब्दस्य भवति सदृश। सादृश्यम् इत्युक्ते सदृश। अस्तु, एकस्य आदिशब्दस्य अर्थः भवति प्रभृतिः, पुनः अपरस्य भवति सदृशः। पुनः अत्रापि अंशद्वयम् अत्रापि अंशद्वयं, तर्हि द्वयोः एकैकशः अन्वयः क्रियते। पुनः भू आदिः इति एकः खण्डः भवति, वा आदिः इति एकः खण्डः भवति। भू आदि इत्यस्य कृते एव उच्यते भूप्रभृतिः। किमुच्यते? भूप्रभृतिः इत्युक्ते भू इत्यतः आरभ्य। अस्तु, पुनः उच्यते वा आदिः। वा आदि इत्यस्यैव कृते अस्माभिः वक्तुं शक्यते वा सदृशः इति। अत्र भू अस्ति वा अस्ति इति, एतत् स्वीकरणीयम्। अस्तु, तो भूप्रभृति वा सदृशः यः भवति तस्य धातुसंज्ञा अन्ये क्रियते। अस्तु, कश्चन प्रश्नः अस्ति? किमिति? ध्वनिः न श्रूयते वा? नेट्वर्क् समस्या स्यात्। अत्र तु म्यूट् नास्ति। इदानीं श्रूयते वा? अस्तु, तर्हि अत्र अस्माभिः द्रष्टुं शक्यते यत् भूश्च वाश्च अत्रापि अंशद्वयं, पुनः आदिश्च आदिश्च अत्रापि अंशद्वयं, द्वयोः परस्परम् अन्वयं कुर्मः चेत् भू आदि वा आदि इति निष्पद्यते। पुनः प्रथम आदिशब्दः यस्य योगः भू इत्यनेन सह भवति तस्य अर्थः भवति प्रभृति। किमिति? वदन्तु। न दृश्यते। नेटवर्क समस्या स्यात् प्रायः। कस्मैश्चित् दृश्यते वा? दृश्यते खलु? अस्तु, अग्रे चलामः। तेषां नेट् समस्या स्यात्। अस्तु, भू वा इत्यत्र आदि आदि इत्यनयोः योगः कृतः चेत् भू आदि। अस्य आदिशब्दस्य अर्थः भवति प्रभृति। अतः अस्माभिः वक्तुं शक्यते भूप्रभृति। अस्तु, भूप्रभृति। पुनः वा इत्यनेन सह भूप्रभृति इति एकः अंशः। पुनः द्वितीयः अंशः कः भवति अस्माकं? वा पुनः आदि। अत्र आदिशब्दस्य सदृशार्थः वा सदृशः। एतत् द्वयं यत्र भवति तस्य धातुसंज्ञा भवति इति अस्माकं सूत्रं वदति। अस्य किञ्चित् कश्चन विचारः अपेक्षितः वर्तते। पश्यामः, भूप्रभृति वा सदृशस्य धातुसंज्ञा भवति इति भूवादयो धातवः इति सूत्रस्य सामान्यतः अर्थः आयाति। इदानीं पश्यामः, भू इति एतत् भ्वादिगणे भूसत्तायाम् इति धातुः पठितमस्ति। आम्। किमिति? अस्तु, करिष्यन्ति। सर्वे म्यूट् कुर्वन्तु कृपया। भूप्रभृति इति वदामः चेत् भूसत्तायाम् इति धातुः अस्ति। कस्मैश्चित् दृश्यते वा? दृश्यते खलु? अस्तु, तर्हि येषां समस्या अस्ति ते अनन्तरं परस्परं प्रष्टुं शक्नुवन्ति। भूसत्तायाम् इति धातुः अस्ति। अतः भूप्रभृति इत्यनेन भू इत्यतः आरभ्य। प्रभृति शब्दस्य को अर्थः इत्युक्ते इतः आरभ्य। अस्य वाक्यखण्डस्य इतः आरभ्य एतस्य स्थाने प्रभृति इति उच्यते। अतः भूप्रभृति इत्युक्ते भू इत्यतः आरभ्य। भू इति धातुपाठस्य प्रथमः धातुः भवति। अतः भू इत्यतः आरभ्य ये केऽपि सन्ति। पुनः ते कथं भवन्तु?
वा सदृशः अपि भवतु सः भूप्रभृति अपि भवतु इत्युक्ते भूप्रभृति इत्यनेन भू इति भ्वादिगणीया धातुः भ्वादि इत्यतः आरभ्य पुनः दशसु गणेषु चुरादिपर्यन्तं धातवः पठिताः। अस्तु धातुपाठे भ्वादिगणादारभ्य चुरादिगणपर्यन्तं दशसु गणेषु धातवः विभक्ताः सन्ति। तेषु प्रथमः धातुः धातुपाठे भूसक्तायाम् इति वर्तते। अतः भूप्रभृति इति कथनेन भू इत्यतः आरभ्य ये केऽपि धातवः इत्युक्ते सर्वोऽपि धातुपाठः गृह्यते। इत्युक्ते धातुपाठे ये केऽपि सन्ति। अस्तु पुनः वा सदृशः इत्युच्यते। वा सदृशः इत्युक्ते वा इति एकं वा इत्यपि धातुः अस्ति गतिगन्धनयोः। वा गतिगन्धनयोः इति धातुः अपि अस्ति। अस्तु अस्माभिः इदानीं यावत् यः वा पठितः सः अव्ययः भवति, किन्तु अयं वा धातुः अस्ति, अत्र यस्य वा इत्यस्य उल्लेखः। अस्तु तर्हि वा गतिगन्धनयोः इति धातुः अस्ति, तो वा सदृशः इति युक्ते सति सादृश्यं च क्रियया ग्राह्यम्। सादृश्यं केन रूपेण ग्राह्यम् अत्र? तो क्रियावाचकत्वेन। इत्युक्ते वा सदृशः इत्युक्ते यथा वा इति धातुः क्रियावाचकः अस्ति तत् सदृशः एव क्रियावाचकः यदि भवति। अतः वा सदृशः इत्यस्य कृते क्रियावाचकः इति शब्दः अपि प्रयोक्तुम् अस्माभिः शक्यते। यतोहि वा सदृशः अत्र सादृश्यं च क्रियावाचकत्वेन ग्राह्यम्। अतः वा सदृशः इत्यस्य अर्थः भवति क्रियावाचकः। अस्तु पुनः भूप्रभृति इत्यनेन भू इत्यतः आरभ्य सर्वेपि धातवः गृह्यन्ते। एवं प्रकारेण भूवादयो धातवः इत्यस्य अर्थः भवति क्रियावाचकः भूवादयः अथवा क्रियावाचिनः भूवादयः धातुसंज्ञकाः भवन्ति। एतस्य कृते ऊर्जकं योजनीयम्। अस्यार्थः अतः भवति क्रियावाचकः भूवादयः धातुसंज्ञकाः भवन्ति। पुनः पश्यामः अत्र वा सदृशः इति उक्तं, भूप्रभृति इति उक्तं। तर्हि भू अपि धातु एतस्य अर्थः सामान्येन स्पष्टः वा? अत्र विशेषणद्वयं धातुसंज्ञायै अपेक्षितम् अस्ति। तत् भूप्रभृति अपि भवतु इत्युक्ते धातुपाठे भू इत्यतः आरभ्य ये केऽपि धातवः पठिताः तत्र तस्य पाठोऽपि भवेत्। पुनः द्वितीयः यः अस्माकम् अपेक्षते कारणं धातुसंज्ञायै तद् भवति वा सादृश्यम्। इत्युक्ते वा यथा क्रियावाचकं भवति तथैव क्रियावाचकोऽपि स भवेत्, तदानीम् एव तस्य धातुसंज्ञा भवितुम् अर्हति। इत्युक्ते धातुपाठे पाठः स्यात् पुनः क्रियावाचकः भवेत्। इदानीम् अस्य अर्थः स्पष्टः वा? अस्य अर्थः स्पष्टः वा? कश्चन प्रश्नः अस्ति? प्रश्नः अस्ति कश्चन? नास्ति मन्ये। अस्तु आं वदन्तु किमिति? किस पद का अर्थ स्पष्ट नहीं है? हाँ, क्रियावाचिनः ये बहुवचन में प्रयोग है ना? क्रियावाचिनः ये बहुवचन का प्रयोग है। वाची, वाचिनो, वाचिनः। वाचिन शब्द का फिर बहुवचन हो जाता है ये क्रियावाचिनः। ऐसे ही क्रियावाचकाः भी कह सकते हैं। क्रियावाचिनः वदन्तु अथवा क्रियावाचकाः वदन्तु, एक एव अर्थः। अस्तु जी, इदानीम् एकः विषयः अस्माभिः अत्र विचार्यते यत्र वा सदृशः इत्यस्य अर्थः भवति अत्र सादृश्यं च क्रियावाचकत्वेन गृह्यते। अतः वा सदृशः इत्यस्यैव अर्थः अस्माभिः वा की तरह हो, वा सदृशं भवतु इत्युक्ते वा सदृशं क्रियावाचकं भवतु।
अनेन किम् आयाति यत् यस्य धातुसंज्ञा अस्माभिः इष्यते सोऽपि क्रियावाचकः भवतु। अतः वा सदृश इत्यस्य क्रियावाचकः इत्यर्थः कृतः सामान्येन। अस्तु, एतदेव अस्माकम् अर्थे अत्र लिखितं क्रियावाचिनः भुवादयो धातुसंज्ञकाः स्युः इति। इदानीम् अस्माभिः एतद् विचार्यते यत् भूवादयो इत्यत्र अंशद्वयं दत्तं खलु, भू प्रभृति वा सदृशः इति। अत्र यदि वा सदृशः न वदिष्यते, यद्यपि अतिरिक्तोऽयं विषयः, किन्तु अस्य विचारं विना एतस्य विषयस्य स्पष्टप्रतिपत्तिः न भवति। अतः अयं विचारः अत्र प्रस्तूयते। पश्यामः, अत्र वा सदृशः इति यदि न भवति तर्हि सूत्रस्वरूपं किम्? भू प्रभृतिः धातवः इत्युक्ते धातुपाठे येषां पाठः ते धातुसंज्ञकाः भवन्ति, तेन का हानिः अस्माकं? सर्वेपि धातवः तत्र पठिताः, अतः तेषां धातुसंज्ञा भविष्यति। किन्तु यदि भू प्रभृति इति केवलम् उच्यते तर्हि धातुपाठे किं पठितं? भू इति पठितं खलु, वा इति पठितं खलु, भू इति धातुपाठे पठितं, वा इति धातुपाठे पठितम्। अतः यदि केवलं वयं वदामः भू प्रभृतिः धातवः इत्युक्ते भू इत्यतः आरभ्य ये केऽपि पठिताः तेषां धातुसंज्ञा भवतु, तर्हि भू इति पृथिव्याः कृतेपि उपयुज्यते खलु, भू इति पृथिव्याः कृतेपि उपयुज्यते। अत्रापि भू इति पठितः, अतः पृथिव्याः वाचकः यः भूशब्दः, पृथिव्याः वाचकः पृथ्वी भवति खलु, पृथिवी अथवा पृथ्वी किमपि वदन्तु, पृथिव्याः वाचकः यः भूशब्दः तस्यापि धातुसंज्ञायाः प्रसङ्गः भवति। कदा? यदा केवलं भू प्रभृति इत्युच्यते। किन्तु यदा वा सदृशः इत्युच्यते, भू प्रभृतिः अपि भवतु वा सदृशः अपि भवतु, तर्हि भू इति आनुपूर्वी तु धातुपाठे पठितः, किन्तु अत्र यः भूशब्दः वर्तते पृथिव्याः वाचकः स वा सदृशः नास्ति, इत्युक्ते क्रियावाचकः नास्ति अयम्। अतः अस्य धातुसंज्ञा न भवति विशेषणद्वयदानेनैव। यदि केवलं भूप्रभृति उच्यते तर्हि पृथिव्याः वाचकस्य भूशब्दस्य पुनः वा इति विकल्पबोधकं भवति, अस्माभिः चर्चितम् अस्ति सूत्रेषु। अतः विकल्पबोधकस्य वा शब्दस्यापि धातुसंज्ञा प्रसङ्गः समापतति। किन्तु अनयोः इत्युक्ते अर्थान्तरे यदा भूशब्दः वा शब्दश्च इत्युक्ते यदा भूशब्दः पृथिव्याः वाचकः अथवा अन्यस्य कस्यचित् अर्थस्य वाचकः अथवा वा इति शब्दः विकल्पस्य बोधकः, तदा तस्य धातुसंज्ञा मास्तु। एतदर्थं विशेषणद्वयं दत्तम् अत्र, भू प्रभृतिः अपि भवतु वा सदृशः अपि भवतु। पुनः यदि केवलं वा सदृशः एतत्तु जातं, भू प्रभृतिः इति केवलं वदामः चेत् अत्र दोषः आयाति। अस्तु, पुनः वा सदृशः इति केवलम् उच्यते चेत् का दोषः? वयम् एवमपि वक्तुं शक्नुमः खलु, वा सदृशः धातुसंज्ञकः भवति इत्युक्ते भू प्रभृतिः भवतु न वा भवतु, किन्तु वा सदृशः भवतु। अथवा अतः सर्वेपि धातुपाठे ये केऽपि पठिताः ते क्रियावाचकाः भवन्ति एव, अतः तेषां धातुसंज्ञा भविष्यति। तर्हि का हानिः? वा सदृशः धातवः इत्येव वदन्तु केवलं। तर्हि अत्र एकः दोषः आयाति, यदि केवलम् अयमंशः उपयुज्यते, यदि केवलं वा सदृशः धातुसंज्ञकः उच्यते तर्हि हिरुक् एकम् अव्ययम् अस्ति। हिरुक् अव्ययस्य यद्यपि व्यवहारे अस्य प्रयोगः इदानीं न दृश्यते तथा, किन्तु हिरुक् इति अव्ययम् अस्ति वर्जनार्थकं। शास्त्रेषु अस्य उल्लेखः अस्ति। हिरुक् अव्ययस्य वर्जनार्थे भवतापि प्रयोगः कर्तुं शक्यते। अतः हिरुक् इति अव्ययं वर्जनार्थे, वर्जनम् इत्युक्ते निवारणं, वर्जनार्थे वर्तते। अतः निवारणं क्रिया भवति खलु, निवारणं क्रिया अस्ति न वा? क्रिया अस्ति खलु। अतः यदि केवलं वदामः वा सदृशः धातुसंज्ञकः भवति इत्युक्ते क्रियावाचकः धातुसंज्ञकः
हिरुक् इति अव्ययपदम् अपि क्रियावाचकम् अस्ति, तर्हि अस्यापि धातुसंज्ञा प्रसङ्गः समापतति। किन्तु एतत् अव्ययम् अस्ति, अस्य धातुसंज्ञा अस्माभिः निनेष्यते। अतः विशेषणद्वयं दत्तं, भूप्रभृतिः वा सदृशः। पुनः पश्यामः, भूप्रभृतिः यदा उच्यते तर्हि हिरुक् इत्यस्य भूप्रभृतिषु पाठः नास्ति। अस्तु, हिरुक् इत्यस्य भूप्रभृतिषु पाठः नास्ति, अतः भूप्रभृति इति विशेषणकारणेन हिरुक् इत्यस्यापि धातुसंज्ञा न भवति। एवं प्रकारेण विशेषणद्वयमपि अनिवार्यम् अस्ति धातुसंज्ञां कर्तुम्। एवं प्रकारेण भूप्रभृतिः अपि स भवतु, क्रियावाचकः अपि भवतु, तदानीम् एव तस्य शब्दस्वरूपस्य धातुसंज्ञा अस्माभिः विधातुं शक्यते। इत्येव उच्यते भूवादयो धातवः इति सूत्रेण। स्पष्टमस्ति वा? कश्चन प्रश्नः? आं वदन्तु। आम्, किम् इति उपसर्गाः क्रियायोगी इति सूत्रम् अस्माभिः पूर्वं पठितं खलु। तस्य प्रयोजनं भवति प्रादीनाम् उपसर्गसंज्ञा विधानं, किन्तु अस्य सूत्रस्य प्रयोजनं भवति भ्वादीनां, भू आदयः ये सन्ति येषाम् आदौ भू वर्तते। इत्युक्ते सम्पूर्णस्य धातुपाठस्य आदौ भू एव वर्तते। अतः भू आदौ येषां तेषां धातुसंज्ञा विधानं भूवादयो धातवः इत्यस्य प्रयोजनं। भ्वादिषु प्रादीनां पाठः नास्ति, अतः द्वयोः किञ्चनपि साम्यं नास्ति, द्वयोः भिन्ना भिन्ना विषयः। अत्र कः सन्देहः? इत्युक्ते इदानीं किम् अस्ति, एतत् संज्ञाद्वयस्य प्रयोजनं सद्यः एव आयास्यति। अस्माभिः पठिष्यते उपसर्गात् धृति धातौ, तर्हि उपसर्गस्यापि ज्ञानं भवेत्, धातोः अपि ज्ञानं भवतु। अतः द्वयोः पृथक् पृथक् अस्माभिः प्रदर्शनं शास्त्रकारेण अत्र कृतमस्ति। एतत् संज्ञाबोधकं सूत्रं। यथा वयम् आद्गुणः इति सूत्रपठनात् प्राक् अदेङ्गुणः इति सूत्रं पठितवन्तः खलु। आद्गुणः इति सूत्रे गुणसंज्ञायाः प्रयोजनमासीत्, अतः ततः पूर्वम् अदेङ्गुणः इति सूत्रं अत्र वरदराजाचार्येण समुल्लिखितं लघुसिद्धान्तकौमुद्यां। तथैव वृद्धिरेचि इति सूत्रपठनात् प्राक् वृद्धिरादेच् इति संज्ञा तैः उक्ता। अतः इदानीम् अस्माभिः यत् सूत्रं पठिष्यते तत् अस्ति उपसर्गात् धृति धातौ इति। तस्मिन् सूत्रे उपसर्गशब्दस्य प्रयोगः पुनः धातुशब्दस्य च प्रयोगः अस्ति। यद्यपि वयं बहुधा व्यवहृतवन्तः, अतः अस्माकं संज्ञानम् अस्ति, किन्तु यः आरम्भात् लघुकौमुदीं पठति सः श्रुतवान् वा, धातुशब्दं श्रुतवान् वा, उपसर्गशब्दं श्रुतवान् वा, इत्युक्ते धातुशब्दम् उच्चारयित्वा धातुशब्दात् लोप्तः। एजादि इण धातुः, इण धातुः इत्यस्य बोधः अस्माकं भवति एति इति शब्दकथनेन, किन्तु धातुशब्दस्य प्रयोगः आचार्येण न कृतः। अतः एति इति रूपं दर्शितं धातु, तेन इण धातुः अपि स्पष्टतया वक्तुं शक्यते स्म। यद्यपि गौरवं तत्र, किन्तु स्पष्टप्रतिपत्तिः इण धातुः वक्तुं शक्यते स्म, किन्तु एति इति रूपं दत्तं, साक्षात् तस्य उपादानं कृतं। धातुशब्दस्य क्वापि प्रयोगः इतः पूर्वं न कृतः, पुनश्च उपसर्गशब्दस्य क्वापि प्रयोगः न कृतः। अतः यः बालः लघुसिद्धान्तकौमुदीं पठितुम् आगतः तस्य उपसर्गस्य ज्ञानं नास्ति, धातुशब्दस्य ज्ञानं नास्ति, धातुसंज्ञा कस्य भवति, उपसर्गसंज्ञा च कस्य भवति इति एतदर्थं सूत्रद्वयम् अत्र इदानीं लिखति आचार्यः, यतोहि तस्य प्रयोजनम् इदानीम् अस्माकं भविष्यति। अस्तु, स्पष्टं वा? धातुः भवति, एण इत्यस्य निर्देशः अस्ति तत्र, तस्य धातुसंज्ञा कथम् इति इदानीमेव ज्ञाप्यते। एण इति धातु, आं वदन्तु।
एतदर्थं न प्रतिपादितं यतोहि व्याख्याकारेण मया उक्तं खलु इण् इति धातुः अस्ति। अस्तु, अवबोधः भवतु, एतदर्थम् उक्तं, किन्तु इण् इत्यस्य धातुसंज्ञा केन प्रमाणेन भवता क्रियमाणम् अस्ति? कश्चन पृच्छति चेत् किं वदिष्यन्ति? व्याकरणं प्रमाणं विना न चलति कदापि। अतः अत्र प्रमाणं प्रदर्शयन्ति। इण् धातु यत् भवता पूर्वं व्यवहृतं तत् अनेन प्रमाणेन व्यवहरन्तु इति संज्ञानं भवेत्। आम्, भुवादेव धातवः इत्यनेनैव। अन्यत् किमपि सूत्रमस्ति वा? धातुसंज्ञाविधायकम् अस्ति, प्रत्ययान्तस्य धातुसंज्ञा क्रियते सनद्यन्त धातवः इत्यनेन। किन्तु साक्षात् धातु पाठे यत् पठितमस्ति, इण् धातु पठितमस्ति, इण् इति धातुशब्देन कथं व्यवहारः तत् इदानीम् अस्माभिः ज्ञायमानम् अस्ति। इण् धातु एत धातुः अनयोः धातुत्वेन कथं व्यवहारः जातः इति इदानीम् अस्माभिः ज्ञायमानः अस्ति। कश्चन वदिष्यति इण् इति धातुः वर्तते, भवान् कथं जानाति? तर्हि इदानीं सप्रमाणं वदतु। भुवादेव धातवः इति सूत्रेण तस्य धातुसंज्ञा क्रियते। यतोहि भूप्रभृतिषु तस्य पाठः अपि अस्ति, सः क्रियावाचकोऽपि अस्ति। अतः इण् इति धातु इति मया सप्रमाणं वक्तुं शक्यते। अस्तु, स्पष्टं खलु? अन्यः कश्चन प्रश्नः? अद्य प्रायः समयः समाप्तः अस्माकं, तो एतावदेव त्यजामः। कश्चन प्रश्नः अस्ति चेत् पृच्छन्तु। श्वः पुनः उपसर्गात् धृति धातौ इति सूत्रं पठिष्यामः। वदन्तु। उपसर्गात् सूत्रमस्ति। आम्,